अथ पंचमोऽध्यायः। प्रथमः पादः। प्राक्रीताच्छः उगवादिभ्यो यत् कम्बलाच्च संज्ञायां विभाषा हविरपूपादिभ्यः तस्मै हितं शरीरावयवाद्यत् खल यव माश तिल वृष ब्रह्मणश्च अजाविभ्यां थ्यन् आत्मन् विश्वजन भोगोत्तरपदात् खः सर्वपुरुषाभ्यां णढञौ माणवचरकाभ्यां खञ् तदर्थं विकृतेः प्रकृतौ छदि रुपधि बलेर्ढञ् ऋषभोपान होर्यः चर्मणोञ् तदस्य तदस्मिन् स्यादिति परिखाया ढञ् प्राग्वतेष्ठञ् आर्हादगोपुच्छ संख्या परिमाणाठक् असमासे निष्कादिभ्यः शताच्च ठन् यता वशते संख्याया अतिशदन्तायाः कन् वतो ऋड्वा विंशति त्रिंशद्भ्यां ड्वुन्न संज्ञायां कंसाट्टिठन् शूर्पादयन्यतरस्यां शतमान विंशतिक सहस्र वसनादण् अध्यर्ध पूर्व द्विगोर्लुग संज्ञायां विभाषा कार्षापण सहस्राभ्यां द्वित्रिपूर्वान् निष्कात् विस्ताच्च विंशतिकात्खः खार्या ईकन् पण पाद माश शताद्यत् शाणाद्वा तेन क्रीतं तस्य निमित्तं संयोगोत्पातौ गोद्व्यचो संख्या परिमाणाश्वादेर्यत् पुत्राच्छ च सर्वभूमि पृथिवीभ्यामणयौ तस्येश्वरः तत्र विदित इति च लोक सर्वलोकाट्ठञ् तस्य वापः पात्रात् ष्ठन् तदस्मिन् वृद्ध्याय लाभ शुल्कोपदा दीयते पूरणार्धाट्ठन् भागाद्यच्च तद्धरति वहत्यावहति भाराद् वंशादिभ्यः वस्नद्रव्याभ्यां ठन्कनौ सम्भवत्यवहरति पचति आढकाचितपात्रात् खोन्यतरस्यां द्विगोष्ठंश्च कुलिजाल्लुक्खौ च सोऽस्यांशवस्नभृतयः तदस्य परिमाणं संख्यायाः संज्ञा संघ सूत्राध्ययनेषु पंक्ति विंशति त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टि सप्तत्यशीति नवतिशतं पञ्चदशतौ वर्गे वा सप्तनोञ् छन्दसि त्रिंशत् चत्वारिंशतोर्ब्राह्मणे संज्ञायां डण् तदर्हति छेदादिभ्यो नित्यं शीर्षच्छेदाद्यच्च दण्डादिभ्यो यत् छन्दसि च पात्राद्घंश्च कडङ्कर दक्षिणाच्छ च स्थाली बिलात् यज्ञर्त्विग्भ्यां घ खञौ पारायण तुरायण चान्द्रायणं वर्तयति संशयमापन्नः योजनं गच्छति पथः ष्कन् पन्थोण नित्यम् उत्तरपथे नाहृतं च कालात् तेन निर्वृत्तं तमधीष्टो भृतो भूतो भावी मासाद्वयसि यत्खञौ द्विगोर्यप् षण्मासाण्यच्च अवयसि ठंश्च समायाः खः द्विगोर्वा रात्र्यः संवत्सराच्च वर्षाल्लुक्च चित्तवति नित्यं षष्टिकाः षष्टिरात्रेण पच्यन्ते वत्सरान्ताच्छन्दसि सम्परिपूर्वात् ख च तेन परिजय्य लभ्य कार्य सुकरम् तदस्य ब्रह्मचर्यं तस्य च दक्षिणा यज्ञाख्येभ्यः तत्र च दीयते कार्यं भववत् व्युष्टादिभ्योन् तेन यथा कथा च हस्ताभ्यां णयतौ सम्पादिनि कर्मवेशाद्यत् तस्मै प्रभवति सन्तापादिभ्यः योगाद्यच्च कर्मण उकञ् समयस्तदस्य प्राप्तं ऋतोरण छन्दसि घस् कालाद्यत् प्रकृष्टे ठञ् प्रयोजनं विशाखाषाढादण् मन्थदण्डयोः अनुप्रवचनादिभ्यश्च समापनात् सपूर्वपदात् ऐकागारिकट् चौरे आकालिकडाद्यन्तवचने तेन तुल्यं क्रिया चेद्वतिः तत्र तस्येव तदर्हम् उपसर्गाच्छन्दसि धात्वर्थे तस्य भावस्त्वतलौ आचत्वात्
ननय पूर्वात् तत्पुरुषादचतुर संगत लवण वट युध कतरसलसेभ्यः पृथ्वादिभ्यः इमनिज्वा वर्णदृढादिभ्यः श्ञय च गुणवचन ब्राह्मणादिभ्यः कर्मणि च स्तेनात् यन्नलोपश्च सख्युर्यः कपिज्ञात्योर्ढक् पत्यन्त पुरोहितादिभ्यो यक् प्राणभृज्जाति वयोवचनोद् गात्रादिभ्योञ हायनान्तयुवादिभ्योण् इगन्ताच्च लघुपूर्वात् योपधाद् गुरूपोत्तमाद् वुञ द्वन्द्व मनोज्ञादिभ्यश्च गोत्रचरणात् श्लाघात्याकार तदवेतेषु होत्राभ्यश्चः ब्रह्मणस्त्वः इति प्रथमः पादः। धान्यानां भवने क्षेत्रे खञ व्रीहि शाल्योर्ढक् यवयवक षष्टिकाद् यत् विभाषा तिलमाशोमा भङ्गाणुभ्यः सर्वचर्मणः कृतः ख खञौ यथामुख सम्मुखस्य दर्शनः खः तत्सर्वादेः पथ्यङ्ग कर्म पत्रपात्रं व्याप्नोति आप्रपदं प्राप्नोति अनुपद सर्वान्नायानयं बद्धा भक्षयति नेयेषु परोवर परम्पर पुत्र पौत्र मनुभवति अवार पारात्यन्तानुकामं गामी समां समां विजायते अद्यश्वीनावष्टब्धे आगवीनः अनुग्वलं गामी अध्वनो यत्खौ अभ्यमित्राच्छ च गोष्ठात् खञ भूतपूर्वे अश्वस्यैकाहगमः शालीनकौपीने अधृष्टा कार्ययोः व्रातेन जीवति साप्तपदीनं सख्यं हय्यङ्गवीनं संज्ञायाम् तस्य पाकमूले पील्वादि करणादिभ्यः कुणजाहचौ पक्षात्तिः तेन वित्तश्चुञचुक्चणपौ विनयभ्यां नानायौ न सह वेहे शालच्छङ्कटचौ सम्प्रोदश्च कटच् अवात्कुटारच्च नते नासिकायाः संज्ञायां टीटञ नाटज् भ्रटचः नेर्बिडज् बिरीसचौ इनच् पिटच्चिकचि च उपाधिभ्यां त्यकन्ना सन्ना रूढयोः कर्मणि घटोठच् तदस्य संजातं तारकादिभ्य इतच् प्रमाणे द्वयसज् दघ्नय मात्रचः पुरुषहस्तिभ्यां मणच यत्तदेतेभ्यः परिमाणे वतुप् किमिदम्भ्यां वोघः किमः संख्यापरिमाणे डति च संख्याया अवयवे तयप् द्वित्रिभ्यां तयस्या यज्वा उभादुदात्तो नित्यं तदस्मिन्नधिकमिति दशान्ताड्डः शदन्तविंशतेश्च संख्याया गुणस्य निमाने मयट् तस्य पूरणे डट् नान्तादसंख्यादेर्मट् थट् च छन्दसि षट् कति कतिपय चतुरां थुक् बहु पूग गण संघस्य तिथुक् वतोरिथुक् द्वेस्तीयः त्रेः सम्प्रसारणं च विंशत्यादिभ्यस्तमडन्यतरस्यां नित्यं शतादि मासार्ध मास संवत्सराच्च षष्ट्यादेश्चा संख्यादेः मतौच्छः सूक्तसाम्नोः अध्यायानुवाकयोर्लुक् विमुक्तादिभ्योन् गोषदादिभ्यो वुन् तत्र कुशलः पथः आकर्षादिभ्यः कन् धनहिरण्यात् कामे स्वाङ्गेभ्यः प्रसिते उदराट्ठगाद्यूने सस्येन परिजातः अंशं हारी तन्त्रादचिरापहृते ब्राह्मणकोष्णिके संज्ञायां शीतोष्णाभ्यां कारिणि अधिकम् अनुकाभिकाभिकः कमिता पार्श्वे नान्विच्छति अयः शूल दण्डाजिनाभ्यां ठक् ठञौ तावतिथं ग्रहणमिति लुग्वा स एषां ग्रामणीः शृङ्खलमस्य बन्धनं करभे उत्क उन्मनाः कालप्रयोजनात् रोगे तदस्मिन्नन्नं प्राये संज्ञायां कुलमाशादय श्रोत्रियश्छन्दोधीते श्राद्धमनेन भुक्तमिनिठनौ पूर्वादिनिः सपूर्वाच्च इष्टादिभ्यश्च छन्दसि परिपन्थि परिपरिणौ पर्यवस्थातरि अनुपद्यन्वेष्टा साक्षाद्द्रष्टरि संज्ञायां क्षेत्रियच् परक्षेत्रे चिकित्स्यः इन्द्रिय मिन्द्रलिङ्ग मिन्द्रदृष्ट मिन्द्रसृष्ट मिन्द्रजुष्ट मिन्द्रदत्तमिति वा
तदस्यास्त्यस्मिन्निति मतुप् रसादिभ्यश्च प्राणिस्थादातो लजन्यतरस्याम् सिद्धमादिभ्यश्च वत्सांसाभ्याम् कामबले फेनादिलच्च लोमादि पामादि पिच्छादिभ्यः शनेलचः प्रज्ञा श्रद्धार्चाभ्योऽणः तपः सहस्राभ्याम् विनीनी अण च सिकता शर्कराभ्याम् च देशे लुबिलचौ च दन्त उन्नत उरच् ऊष सुषि मुष्क मधोरः द्युद्रुभ्याम् मह केशाद्वोन्यतरस्याम् गाण्ड्यजगात् संज्ञायाम् काण्डाण्डादीरन्नीरचौ रजः कृष्या सुतिपरिषदो वलच् दन्तशिखात् संज्ञायाम् ज्योत्स्ना तमिस्रा शृङ्गिणोर्जस्विन्नूर्जस्वल गोमिन् मलिन मलीमसाः अत इनिठनौ व्रीह्यादिभ्यश्च तुन्दादिभ्य इलच्च एकगोपूर्वाठ्ठय नित्यम् शतसहस्रान्ताच्च निष्कात् रूपादाहत प्रशंसयोर्यप् अस्माया मेधा स्रजो विनिः बहुलम् छन्दसि ऊर्णायायुस् वाचोऽग्मिनिः आलजाटचौ बहुभाषिणि स्वामिन्नैश्वर्ये अर्ष आदिभ्योच् द्वन्द्वोपतापगर्ह्यात् प्राणिस्थादिनिः वातातीसाराभ्याम् कुक्च वयसि पूरणात् सुखादिभ्यश्च धर्मशीलवर्णान्ताच्च हस्ताज्जातौ वर्णाद् ब्रह्मचारिणि पुष्करादिभ्यो देशे बलादिभ्यो मतुबन्यतरस्याम् संज्ञायाम् मन्माभ्याम् कंशम्भ्याम् बभयुस्तीतुतयसः तुन्दिबलिवटेर्भः अहम् शुभमोर्युस् इति द्वितीयः पादः। तृतीयः पादः प्राग्दिशो विभक्तिः किं सर्वनाम बहुभ्यो द्व्यादिभ्यः इदम् इष् एते तौ रथोः एतदोन् सर्वस्य सोऽन्यतरस्याम् दि पञ्चम्यास्तसिल् तसेश्च पर्यभिभ्याम् च सप्तम्यास्त्रल् इदमोहः किमोत् वाह चच्छन्दसि इतराभ्योऽपि दृश्यन्ते सर्वैकान्य किं यत्तदः कालेदा इदमोर्हिल् अधुना दानीं च तदोदा च तयोर्दार्हिलौ चच्छन्दसि अनद्यतने ह्रिलन्यतरस्याम् सद्यः परुत्परार्यैषमः परेद्यव्यद्य पूर्वेद्यु रन्येद्यु रन्यतरेद्यु ऋतरेद्यु रपरेद्यु रधरेद्यु रुभयेद्यु रुत्तरेद्युः प्रकारवचने थाल् इदमस्थमुः किमश्च था हेतौ चच्छन्दसि दिक्शब्देभ्यः सप्तमी पञ्चमी प्रथमाभ्यो दिग्देश कालेष्वस्तातिः दक्षिणोत्तराभ्यामतसुच् विभाषा परावराभ्याम् अञ्चेर्लुक् उपर्युपरिष्टात् पश्चात् पश्च पश्चाचच्छन्दसि उत्तराधर दक्षिणादातिः एन वन्यतरस्याम दूरे पञ्चम्याः दक्षिणादाच् आहि च दूरे उत्तराच्च पूर्वाधरावराणामसि पुरधवश्चैषाम् अस्ताति च विभाषावरस्य संख्याया विधार्थे धा अधिकरणविचाले च एकाद्धो ध्यमुयन्यतरस्याम् द्वित्र्योश्च धमुय एधाच्च याप्ये पाशप् पूरणाद्भागे तीयादन् प्रागेकादशभ्योच्छन्दसि षष्ठाष्टमाभ्याम् य च मानपश्वङ्गयोः कन् लुकौ च एकादाकिनिच्चासहाये भूतपूर्वे चरट् षष्ठ्या रूप्य च अतिशायने तमविष्ठनौ तिङश्च द्विवचन विभज्योपपदे तरबीयसुनौ अजादी गुणवचनादेव तुच्छन्दसि प्रशस्यस्य श्रः ज्य च वृद्धस्य च अन्तिकबाढयोर्नेदसाधौ युवाल्पयोः कनन्यतरस्याम् विन्मतोर्लुक् प्रशंसायाम् रूपप् ईषदसमाप्तौ कल्पब्देश्य देशीयरः विभाषासुपो बहुच् पुरस्तात्तु प्रकारवचने जातीयर् प्रागिवात्कः अव्यय सर्वनाम्नामकच् प्राक्टेः कस्य च दः अज्ञाते कुत्सिते संज्ञायाम् कन् अनुकम्पायाम् नीतौ च तद्युक्तात् बह्वचो मनुष्य नाम्नष्ठज्वा घनिलचौ च प्राचामुपादे रडज्बुचौ च जातिनाम्नः कन् अजिनान्तस्योत्तरपदलोपश्च
ठाजादावूर्ध्वम् द्वितीया दचः शेवल सुपरि विशाल वरुणार्यमादीनाम् तृतीयात् अल्पे ह्रस्वे संज्ञायाम् कन् कुटी शमी शुण्डाभ्यो रः कुत्वाडुपच् कासुगोणिभ्याम् ष्टरच् वत्सोक्षाश्वर्ष भेभ्यश्च तनुत्वे किम् यत्तदो निर्धारणे द्वयोरेकस्य डतरच् वा बहूनाम् जातिपरिप्रश्ने डतमच् एकाच्च प्राचाम् अवक्षेपणे कन् इवे प्रतिकृतौ संज्ञायाम् च लुम् मनुष्ये जीविकार्थे चापण्ये देवपथादिभ्यश्च वस्तेर्ढञ् शिलायाढः शाखादिभ्यो यत् द्रव्यम् च भव्ये कुशाग्राच्छः समासाच्च तद्विषयात् शर्करादिभ्योऽण् अङ्गुल्यादिभ्यष्ठक् एकशालायाष्ठजन्यतरस्याम् कर्कलोहितादीक प्रत्नपूर्व विश्वे मात्थाल् छन्दसि पूगान्यो ग्रामणी पूर्वात् व्रातच् फयो रस्त्रियाम् आयुधजीवि संघान्यड् वाहिकेश्व ब्राह्मण राजन्यात् वृकाट्यण्यन् दामन्यादि त्रिगर्त षष्ठाच्छः पर्श्वादि यौधेयादिभ्यामणयौ अभिजित् विदभृत् छालावत् छिखावत् छमीव दूर्णावत् छ्रुमदणोऽञ् न्यादयस्तद्राजाः इति तृतीयः पादः। चतुर्थः पादः पादशतस्य संख्यादेर्वीप्सायाम् वुन् लोपश्च दण्ड व्यवसर्गयोश्च स्थूलादिभ्यः प्रकारवचने कन् अनत्यन्तगतौ तात न सामि वचने बृहत्या आच्छादने अषडक्षा शितङ्ग्वलङ्कर्मालम् पुरुषाध्युत्तरपदात्खः विभाषाञ्चेर दिक् स्त्रियाम् जात्यन्ताच्छ बन्धुनि स्थानान्ताद्विभाषा सस्थानेनेति चेत् किमेत्तिङव्यय घादाम्व द्रव्य प्रकर्षे अमुचच्छन्दसि अनुगादिनष्ठक् णचः स्त्रियामय अणिनुणः विसारिणो मत्स्ये संख्यायाः क्रियाभ्यवृत्तिगणने कृत्वसुच् द्वित्रिचतुर्भ्यः सुच् एकस्य सकृच्च विभाषा बहोर्धा विप्रकृष्टकाले तत्प्रकृतवचने मयट् समूहवच्च बहुषु अनन्तावसथेतिह भेषजान्यः देवतान्तात् तादर्थ्ये यत् पादार्घाभ्याम् च अतिथेर्यः देवात्तल् अवेहिकः यावादिभ्यः कन् लोहितान्मणौ वर्णे चानित्ये रक्ते कालाच्च विनयादिभ्यष्ठक् वाचो व्याहृतार्थायाम् तद्युक्तात् कर्मणोण् ओषधेरजातौ प्रज्ञादिभ्यश्च मृदस्तिकन् सस्नौ प्रशंसायाम् वृकज्येष्ठाभ्याम् तिल् तातिलौ च छन्दसि बह्वल्पार्थाच्छस्कारकादन्यतरस्याम् संख्यैकवचनाच्च वीप्सायाम् प्रतियोगे पञ्चम्यास्तसिः अपादाने चाहीयरुहोः अतिग्रहाव्यथन क्षेपेष्वकर्तरि तृतीयायाः हीयमान पापयोगाच्च षष्ठ्या व्याश्रये रोगाच्चापनयने कृभ्वस्तियोगे सम्पद्यकर्तरि च्विः अरुर्मनश्चक्षुश्चेतो रहो रजसाम् लोपश्च विभाषा साति कार्त्स्न्ये अभिविधौ सम्पदा च तदधीनवचने देयेत्रा च देव मनुष्य पुरुष पुरु मर्त्येभ्यो द्वितीया सप्तम्योर्बहुलम् अव्यक्तानुकरणाद् द्व्यजवरार्धादनितौ डाच् क्रियो द्वितीय तृतीय शम्ब बीजात् कृशौ संख्यायाश्च गुणान्तायाः समयाच्च यापनायाम् सपत्र निष्पत्रादतिव्यथने निष्कुलान् निष्कोषणे सुखप्रियादानुलोम्ये दुःखात् प्रातिलोम्ये शूलात् पाके सत्यादशपथे मद्रात् परिवापणे समासान्ताः न पूजनात् किमः क्षेपे नयस्तत्पुरुषात् पथो विभाषा बहुव्रीहौ संख्येये डज बहुगणात् ऋक्पूरब्धूः पथामानक्षे अच् प्रत्यन्वव पूर्वात् सामलोम्नः अक्ष्णो दर्शनात् अचतुर विचतुर सुचतुर स्त्री पुंसधेन्वन डुहर् सामवाङ्मन साक्षि भ्रुवदार गवोर्वष्ठीव पदष्ठीव नक्तम्
दिवरात्रिं दिवाहर्दिव सरजस निःश्रेयस पुरुषायुष द्व्यायुष त्रायुषर्ग्य जुषजातोक्ष महोक्ष वृद्धोक्षो पशुनगोष्ठश्वाः ब्रह्महस्तिभ्यां वर्चसः अवसमन्धेभ्यस्तमसः श्वसो वसीयः श्रेयसः अन्ववतप्तात् रहसः प्रतेरुरसः सप्तमी स्थात् अनुगवमायामे द्विस्तावा त्रिस्तावा वेदिः उपसर्गादध्वनः तत्पुरुषस्याङ्गुलेः संख्याव्ययादेः अहः सर्वैकदेश संख्यातपुण्याच्च रात्रेः अहनोर्न एतेभ्यः न संख्यादेः समाहारे उत्तमैकाभ्यां च राजाः सखिभ्यश्टच् घोरतद्धितलुकि अग्राख्याया मुरसः अनोष्मायः सरसां जातिसंज्ञयोः ग्रामकौटाभ्यां च तक्ष्णः अतेः शुनः उपमानादप्राणिषु उत्तरमृगपूर्वाच्च सख्त्नः नावो द्विगोः अर्धाच्च खार्याः प्राचां द्वित्रिभ्या मञ्जलेः अनसन्तान्नपुंसकात् छन्दसि ब्रह्मणो जानपदाख्यायां कुमहद्भ्या मन्यतरस्यां द्वन्द्वाच्युदशहन्तात् समाहारे अव्ययी भावे शरत्प्रभृतिभ्यः अनश्च नपुंसकादन्यतरस्यां नदी पौर्णमास्याग्रहायणीभ्यः झयः गिरेश्च सेनकस्य बहुव्रीहौ सख्यक्ष्णोः स्वाङ्गात् षच् अङ्गुलेर्दारुणि द्वित्रिभ्यां शमूर्ध्नः अप् पूरणी प्रमाण्योः अन्तर्बहिर्भ्यां च लोम्नः अयनासिकायाः संज्ञायां नसं चास्थूलात् उपसर्गाच्च सुप्रातसुष्व सुदिव शारिकुक्ष चतुरश्रैणीपदाजपद प्रोष्ठपदाः नयदुःसुभ्यो हलिसख्योरन्यतरस्यां नित्यमसिच् प्रजामेधयोः बहुप्रजाश्छन्दसि धर्मादनिच् केवलात् जम्भा सुहरित तृण सोमेभ्यः दक्षिणेर्मा लुब्धयोगे इच् कर्मव्यतिहारे द्विदण्ड्यादिभ्यश्च प्रसम्भ्यां जानुनोर्ज्युः ऊर्ध्वाद्विभाषा ऊधसोनं धनुषश्च वा संज्ञायां जायायानिं गन्धस्येदुत्पूति सुरभिभ्यः अल्पाख्यायाम् उपमानाच्च पादस्य लोपो हस्त्यादिभ्यः कुम्भपदीषु च संख्यासु पूर्वस्य वयसि दन्तस्य दत्रि छन्दसि च स्त्रियां संज्ञायां विभाषा श्यावारोकाभ्याम् अग्रान्त शुद्ध शुभ्र वृष वराहेभ्यश्च ककुदस्यावस्थायां लोपः त्रिककुत्पर्वते उद्विभ्यां काकुदस्य पूर्णाद्विभाषा सुहृद् दुर्हृदौ मित्रामित्रयोः उरः प्रभृतिभ्यः कप् इनः स्त्रियां नद्यरितश्च शेषाद्विभाषा न संज्ञायां ईयसश्च वन्दिते भ्रातुः ऋतश्छन्दसि नाडीतन्त्र्योः स्वाङ्गे निष्प्रवाणिश्च इति पञ्चमोऽध्यायः। अथ षष्ठोऽध्यायः। प्रथमः पादः। एकाचोद्वे प्रथमस्य अजादेर्द्वितीयस्य नन्द्राः संयोगादयः पूर्वोऽभ्यासः उभे अभ्यस्तम् जक्षित्यादयः षट् तुजादीनां दीर्घोऽभ्यासस्य लिटि धातोरनभ्यासस्य संयङोः श्लौ चङि दाश्वान् साह्वान् मीढ्वांश्च शङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे बन्धुनि बहुव्रीहौ वचि स्वपि यजादीनां किति ग्रहि ज्या वयि व्यधि वष्टि विचति वृश्चति पृच्छति भृज्यतीनां ङिति च लिट्यभ्यासस्योभयेषां स्वापेश्चङि स्वपि स्यमि व्येयां यङि न वशः चायः की स्फायः स्फी निष्ठायां स्त्यः प्रपूर्वस्य द्रवमूर्ति स्पर्शयोः श्यः प्रतेश्च विभाषाभ्यवपूर्वस्य श्रुतं पाके प्यायः पी लिड्यङोश्च विभाषाश्वेः णौ च संश्चङोः वः सम्प्रसारणमभ्यस्तस्य च बहुलं छन्दसि चायः की अपस्पृधेथा मानृचुरानृहुष् चिच्युषे तित्याज श्राताः श्रितमा शीरा शीर्ताः न सम्प्रसारणे
संप्रसारणं लिटिवयो यः वश्चास्यान्यतरस्यां किति वेयः ल्यपि च ज्यश्च व्यश्च विभाषा परेः आदे च उपदेशेषिति नव्यो लिटि स्फुरति स्फुलत्योर्घञि क्रीञ्जीनां णौ सिद्ध्यतेर पारलौकिके मीनाति मिनोति दीङां ल्यपि च विभाषा लीयतेः खिदेश्छन्दसि अपगुरोऽणमुलि चिस्फुरोर्णौ प्रजने वीयतेः बिभेतेर्हेतुभये नित्यं स्मयतेः सृजदृशोर्झल्यमकिति अनुदात्तस्य चर्दुपधस्यान्यतरस्यां शीर्षांश्छन्दसि ये च तद्धिते पद्दन्नो मासृन्निशसन् यूषन् दोषन् यकन् छकन्नुदन्ना संयच्छस्प्रभृतिषु धात्वादेः शहसः णोनः लोपो व्योर्वलि वेरपृक्तस्य हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् एङ् ह्रस्वात् सम्बुद्धेः शेषच्छन्दसि बहुलम् ह्रस्वस्य पिति कृति तुक् संहितायां छे च आङ्माङ्गोश्च दीर्घात् पदान्ताद्वा इको यणचि एचोयवायावः वान्तोयि प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवय्ये च छन्दसि एकः पूर्वपरयोः अन्तादिवच्च षत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचि एत्येधत्यूट्सु आटश्च उपसर्गादृति धातौ वासुप्यापिशलेः औतोंशसोः एङि पररूपम् ओमाङ्गोश्च उस्यपदान्तात् अतो गुणे अव्यक्तानुकरणस्यात् इतौ नाम्रेडितस्यान्त्यस्य तु वा अकः सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्जसि च वा छन्दसि अमि पूर्वः सम्प्रसारणाच्च एङः पदान्तादति ङसि ङसोश्च ऋत उत् ख्यत्यात्परस्य अतोरोरप्लुतादप्लुते हषि च प्रकृत्यान्तः पादम् अव्यादवद्यादवक्रम् रव्रताय मवन्त्ववस्युषु च यजुश्चुरः आपोजुषाणो वृष्णो वर्षिष्ठे अम्बे अम्बाले अम्बिके पूर्वे अङ्ग इत्यादौ च अनुदात्ते च कुधपरे अवपथासि च सर्वत्र विभाषागोः अवङ् स्फोटायनस्य इन्द्रे च प्लुतप्रगृह्या अचि नित्यम् आङ्गोऽनुनासिकश्छन्दसि इको सवर्णे शाकल्यस्य ह्रस्वश्च ऋत्यकः अप्लुतवदुपस्थिते ई चाक्रवर्मणस्य दिव उत् एतत्तदोः सुलोपो कोरनय समासे हलि स्यश्छन्दसि बहुलम् सोचिलोपे चेत् पादपूरणम् सुट्कात् पूर्वः सम्परिभ्याम् करोतौ भूषणे समवाये च उपात् प्रतियत्न वैकृत वाक्याध्याहारेषु किरतौ लवने हिंसायाम् प्रतेश्च अपाच्चतुष्पाच्छकुनिष्वा लेखने कुस्तुम्बु ऋणि जातिः अपरस्पराः क्रियासातत्ये गोष्पदम् सेविता सेवित प्रमाणेषु आस्पदम् प्रतिष्ठायाम् आश्चर्यमनित्ये वर्चस्के वस्करः अपस्करोरथाङ्गम् विष्किरः शकुनौ वा ह्रस्वाच्चन्द्रोत्तरपदे मन्त्रे प्रतिष्कषश्च कषेः प्रस्कण्व हरिश्चन्द्रावृषी मस्करमस्करिणौ वेणु परिव्राजकयोः कास्तीराजस्तुन्दे नगरे पारस्कर प्रभृतीनि च संज्ञायाम् अनुदात्तम् पदमेकवर्जम् कर्षात्वतो घयोऽन्त उदात्तः उञ्छादीनाम् च अनुदात्तस्य च यत्रोदात्तलोपः धातोः चितः तद्धितस्य कितः तिसृभ्यो जसः चतुरः शसि सावेकाचस्तृतीयादिर्विभक्तिः अन्तोदात्तादुत्तरपदादन्यतरस्यामनित्यसमासे अञ्चेश्छन्दस्य सर्वनामस्थानम् ऊडिदम् पदाद्यप्पुं रैद्युभ्यः अष्टनो दीर्घात् शतुरनुमो नद्यजादी उदात्तयणो हल्पूर्वात् नोङ् धात्वोः ह्रस्वनुड्भ्याम् मतुप् नामन्यतरस्याम् न्याश्छन्दसि बहुलम् षट् त्रिचतुर्भ्यो हलादिः झल्युपोत्तमम् विभाषा भाषायाम् नगोष्वन् साववर्ण राडङ् कृङ् कृद्भ्यः दिवो झल् नृ चान्यतरस्याम् तित्स्वरितम्
तास्यनुदात्तेऽङ्गिरदुपदेशाल्ल सार्वधातुकमनुदात्त महन्विङोः आदिः सिचोऽन्यतरस्याम् स्वपादिहिंसा मत्स्यनिटि अभ्यस्तानामादिः अनुदात्ते च सर्वस्य सुपि भी ह्री भ्री हु मद जन धन दरिद्रा जागराम प्रत्ययात् पूर्वं पिति लिति आदिर्णमुल्यन्यतरस्याम् अचः कर्तृयकि थलिच सेटीडन्तो वा जिनित्यादिर्नित्यम् आमन्त्रितस्य च पथिमथोः सर्वनामस्थाने अन्तश्च तवै युगपत् क्षयो निवासे जयः करणम् वृषादीनाम् च संज्ञायामुपमानम् निष्ठा च द्व्यजनात् शुष्कधृष्टौ आशितः कर्ता रिक्ते विभाषा जुष्टार्पिते च छन्दसि नित्यम् मन्त्रे युष्मदस्मदोर्ङसि ङयि च यतो नावः ईडवन्द वृषंसदुहाम् ण्यतः विभाषा वेण्विन्धानयोः त्याग राग हास कुह श्वठ क्रथानाम् उपोत्तमम् रीति चङ्न्यतरस्याम् मतोः पूर्वमात् संज्ञायाम् स्त्रियाम् अन्तोवत्याः ईवत्याः चौ समासस्य इति प्रथमः पादः। द्वितीयः पादः बहुव्रीहौ प्रकृत्या पूर्वपदम् तत्पुरुषे तुल्यार्थ तृतीया सप्तम्युपमानाव्यय द्वितीया कृत्याः वर्णो वर्णेष्वनेते गाधलवणयोः प्रमाणे दायाद्यम् दायादे प्रतिबन्धि चिरकृच्छ्रयोः पदे पदेशे निवाते वातत्राणे शारदे नार्तवे अध्वर्यु कषाययोर्जातौ सदृश प्रतिरूपयोः सादृश्ये द्विगौ प्रमाणे गन्तव्यपण्यम् वाणिजे मात्रोपज्योपक्रमच्छाये नपुंसके सुखप्रिययोर्हिते प्रीतौ च स्वं स्वामिनि पत्यावैश्वर्ये न भुवाक्चिद्दिधिषु वा भुवनम् आशंका बाध नेदीयःसु संभावने पूर्वे भूतपूर्वे सविध सनीड समर्याद सवेश सदेशेषु सामीप्ये विस्पष्टादीनि गुणवचनेषु श्रज्यावमकन् पापवत्सु भावे कर्मधारये कुमारश्च आदिः प्रत्येनसि पूगेष्वन्यतरस्याम् इगन्त काल कपाल भगाल शरावेषु द्विगौ बह्वन्यतरस्याम् दृष्टिवितस्त्योश्च सप्तमी सिद्ध शुष्क पक्व बन्धेष्वकालात् परिप्रत्युपापा वर्ज्यमाना होरात्रा वयवेषु राजन्य बहुवचन द्वन्द्वेन्धक वृष्णिषु संख्या आचार्योपसर्जनश्चान्ते वासी कार्तकौच पादयश्च महान् व्रीह्य पराह्ण गृष्टिश्वास जाबाल भार भारत हैलिहिल रौरव प्रवृद्धेषु क्षुल्लकश्च वैश्वदेवे उष्ट्रः सादिवाम्योः गौः साद सादि सारथिषु कुरुगार्हपतरिक्त गुर्व सूत जर त्यश्लील दृढरूपा पारे वडवा तैतिलकद्रूः पण्यकम्बलो दासीभाराणाम् च चतुर्थी तदर्थे अर्थे कृते च कर्मधारये निष्ठा अहीने द्वितीया तृतीया कर्मणि गतिरनन्तरः तादौ चनिति कृत्यतौ तवै चान्तश्च युगपत् अनिगन्तोञ्चतौ व प्रत्यये न्यधी च ईषदन्यतरस्याम् हिरण्यपरिमाणम् धने प्रथमोचिरोपसम्पत्तौ कतरकतमौ कर्मधारये आर्यो ब्राह्मणकुमारयोः राजा च षष्ठी प्रत्येनसि कृते नित्यार्थे ग्रामः शिल्पिनि राजा च प्रशंसायाम् आदिरुदात्तः सप्तमी हारिणौ धर्म्ये हरणे युक्ते च विभाषाध्यक्षे पापं च शिल्पिनि गोत्रान्ते वासि मानव ब्राह्मणेषु क्षेपे अंगानि मैरेये भक्ताख्यास्तदर्थेषु गोबिडाल सिंह सैन्धवेषूपमाने अके जीविकार्थे प्राचाम् क्रीडायाम् अणिनियुक्ते शिल्पिनि चाक्रियः संज्ञायाम् च गोतन्तियवम् पाले णिनिः उपमानम् शब्दार्थ प्रकृतावेव युक्तारोह्यादयश्च दीर्घकाश तुष भ्राष्ट्र वटम् जे अन्त्यात् पूर्वम् बहवचः ग्रामे निवसन्तः घोषादिषु च छात्र्यादयः शालायाम्
प्रस्थे वृद्ध मकर्क्यादीनां मालादीनां च अमहन्नवं नगरे नुदीचाम् अर्मे चावरणं द्यच् त्र्यच् न भूताधिक संजीव मद्राश्म कज्जलम् अन्तः सर्वं गुणकार्त्स्न्ये संज्ञायां गिरिनिकाययोः कुमार्यां वयसि उदके केवले द्विगौ क्रतौ सभायां नपुंसके पुरे प्राचाम् अरिष्टगौडपूर्वे च न हास्तिन फलकमार्देयाः कुसूल कूप कुंभ शालम बिले दिक्शब्दा ग्रामजनपदाख्यानचानराटेषु आचार्योपसर्जनश्चान्ते वासीनि उत्तरपदवृद्धौ सर्वं च बहुव्रीहौ विश्वं संज्ञायाम् उदराश्वेषुषु क्षेपे नदीबन्धुनि निष्ठोपसर्गपूर्वमन्यतरस्याम् उत्तरपदादिः करणो वर्णलक्षणात् संज्ञौपम्ययोश्च कण्ठ पृष्ठ ग्रीवा जङ्घं च शृङ्गमवस्थायां च नयो जरमर मित्रभृताः सोर्मनसी अलोमोषसी क्रत्वादयश्च आद्युदात्तं द्व्यच्छन्दसि वीरवीर्यौ च कूल कीर तूल मूल शालाक्ष सममव्ययी भावे कंस मंथ शूर्प पाय्य काण्डं द्विगौ तत्पुरुषे शालायां नपुंसके कन्था च आदिश्चिहणादीनां चेल खेट कटुककाण्डं गर्हायां चीरमुपमानं पलल सूप शाकं मिश्रे कूल सूद स्थल कर्षाः संज्ञायाम् अकर्मधार्ये राज्यं वर्ग्यादयश्च पुत्रः पुंभ्यः नाचार्य राजर्क्विक् संयुक्त ज्ञात्याख्येभ्यः चूर्णादीन्य प्राणिषष्ठ्याः षट्च काण्डादीनि कुण्डं वनं प्रकृत्याभगालं शितेर्नित्या बह्वज् बहुरीहावभसत् गतिकारकोपपदात्कृत् उभे वनस्पत्यादिषु युगपत् देवता द्वन्द्वे च नोत्तरपदेनुदात्ता दाव पृथिवी रुद्र पूष मन्थिषु अन्तः थाथ घञक्ताज वित्रकाणां सूपमानात्तः संज्ञायामनाचितादीनां प्रवृद्धादीनां च कारकाद्दत्तश्रुतयोरेवाशिषि इत्थं भूतेन कृतमिति च अनोभावकर्मवचनः मन क्तिन् व्याख्यान शयनासन स्थान याजकादिक्रीताः सप्तम्याः पुण्यम् ऊनार्थकलहं तृतीयायाः मिश्रं चानुपसर्गमसन्धौ नयो गुणप्रतिषेधे सम्पाद्यर्ह हिताल मर्थास्तद्धिताः ययतोश्चातदर्थे अचकावशक्तौ आक्रोशे च संज्ञायां कृत्योकेष्णुच्चार्वादयश्च विभाषा त्रिण्णन्न तीक्ष्ण शुचिषु बहुव्रीहाविदमेतत्तद्भ्यः प्रथमपूरणयोः क्रियागणने संख्यायाः स्तनः विभाषा छन्दसि संज्ञायां मित्राजिनयोः व्यवायिनोऽन्तरं मुखं स्वाङ्गं नाव्ययदिक्शब्द गोमहत् स्थूल मुष्टि पृथु वत्सेभ्यः निष्ठोपमाना दन्यतरस्यां जातिकालसुखादिभ्यो नाच्छादनात् क्तो कृतमित प्रतिपन्नाः वाजाते नयसुभ्यां कपि पूर्वं ह्रस्वान्तेन्त्यात् पूर्वं बहोर्नय वदुत्तरपदभूम्नि न गुणादयो वयवाः उपसर्गात् स्वाङ्गं ध्रुवमपरशु वनं समासे अन्तः अन्तश्च न निविभ्यां परेरभितो भाविमण्डलं प्रादस्वाङ्गं संज्ञायां निरुदकादीनि च अभेर्मुखम् अपाच्च स्फिग पूत वीणाञ्जोध्वकुक्षि सीर नाम नाम च अधेरुपरिस्थम् अनोरप्रधानकनीयसि पुरुषश्चान्वादिष्टः अतेर कृत्पदे नेरनिधाने प्रतेरन्श्वादयस्तत्पुरुषे उपाध्यजजिन मगौरादयः सोरवक्षेपणे विभाषोत्पुच्छे द्वित्रिभ्यां पाद्दन्मूर्धसु बहुव्रीहौ सक्थं चाक्रान्तात् परादिश्छन्दसि बहुलम् इति द्वितीयः पादः। तृतीयः पादः अलुगुत्तरपदे पंचम्याः स्तोकादिभ्यः ओजः सहोम्भस्तमसस्तृतीयायाः मनसा संज्ञायाम् आज्ञायिनि च आत्मनश्च वैयाकरणाख्यायां चतुर्थ्याः परस्य च हलदन्तात् सप्तम्याः
संज्ञायां कारनाम्नि च प्राचां हलादौ मध्याद् गुरौ अमूर्धमस्तकात् स्वाङ्गादकामे बन्धे च विभाषा तत्पुरुषे कृति बहुलम् प्रावृट् शरत् कालदिवाम्जे विभाषा वर्ष क्षर शरवरात् घकालतनेषु कालनाम्नः शयवास वासिष्व कालात् नेन सिद्ध बध्नातिषु च स्थे च भाषायां षष्ठ्या आक्रोशे पुत्रेण्यतरस्यां ऋतो विद्या योनि सम्बन्धेभ्यः विभाषा स्वस्त्रीपत्योः आनङ्घृतो द्वन्द्वे देवता द्वन्द्वे च ईदग्नेः सोमवरुणयोः इद्वृद्धौ दिवो द्यावा दिवसश्च पृथिव्याम् उषासोषसः मातरपितरावुदीचाम् पितरा मातरा च छन्दसि स्त्रियाः पुंवद्भाषितपुंस्कादनु समानाधिकरणे स्त्रियामपूरणी प्रियादिषु तसिलादिष्वा कृत्वसुचः क्यङ्मानिनोश्च न कोपधायाः संज्ञापूरण्योश्च वृद्धिनिमित्तस्य च तद्धितस्या रक्तविकारे स्वाङ्गाच्चेतः जातेश्च पुंवत् कर्मधारय जातीय देशीयेषु घ रूप कल्प चेलट् ब्रुव गोत्रमतहतेषु ञो नेकाचो ह्रस्वः नद्याः शेषस्यान्यतरस्याम् उगितश्च आन्महतः समानाधिकरण जातीययोः द्व्यष्टनः संख्यायाम बहुव्रीह्यशीत्योः त्रेस्त्रयः विभाषा चत्वारिंशत् प्रभृतौ सर्वेषाम् हृदयस्य हृल्लेख यदण्लासेषु वा शोकश्यञ् रोगेषु पादस्य पदाज्याति गोपहतेषु पद्यत्यतदर्थे हिमकाशिहतिषु च ऋचहषे वा घोषमिश्रशब्देषु उदकस्योदः संज्ञायाम् पेशम् वास वाहनधिषु च एकहलादौ पूरयितव्येन्यतरस्याम् मन्थौदन सक्तु बिन्दु वज्र भार हार विवध गाहेषु च इको ह्रस्वोऽज्ञो गालवस्य एकतद्धिते च ज्ञापोः संज्ञा छन्दसोर्बहुलम् त्वे च इष्टकेशी कामालानाम् चित तूल भारिषु खित्यनव्ययस्य अरुर्द्विषदजन्तस्य मुम् इच एकाचोम् प्रत्ययवच्च वाचम्यम पुरन्दरौ च कारे सत्यागदस्य श्येनतिलस्य पातेये रात्रेः कृति विभाषा न लोपो नयः तस्मान्नुडचि न भ्राण् न पान् न वेदा न सत्या न मुचि न कुल नख नपुंसक नक्षत्र नक्र नाकेषु प्रकृत्या एकादिश्चैकस्य चादुक् नगो प्राणिष्वन्यतरस्याम् सहस्य सह संज्ञायाम् ग्रन्थान्ताधिके च द्वितीये चानुपाख्ये अव्ययी भावे चाकाले वोपसर्जनस्य प्रकृत्याशिषि समानस्य छन्दस्य मूर्ध प्रभृत्युदर्केषु ज्योतिर्जनपद रात्रि नाभि नाम गोत्र रूप स्थान वर्ण वयोवचन बन्धुषु चरणे ब्रह्मचारिणि तीर्थे ये विभाषोदरे दृग्दृशवतुषु इदं किमोरीष्की आसर्वनाम्नः विश्वदेवयोश्च टेरद्र्यञ्चतौ व प्रत्यये समः समी तिरसस्तिर्यलोपे सहस्य सध्रिः सधमादस्थयोश्छन्दसि द्व्यन्तरूपसर्गेभ्योपईत् ऊदनोर्देशे अषष्ठ्य तृतीयास्थस्यान्यस्य दुगा शीरा शास्थास्थितोत्सुकोतिकारक रागच्छेषु अर्थे विभाषा कोः कत् तत्पुरुषेचि रथवदयोश्च तृणे च जातौ कापथ्यक्षयोः ईषदर्थे विभाषा पुरुषे कवं चोष्णे पथि चच्छन्दसि पृषोदरादीनि यथोपदिष्टम् संख्या विसाय पूर्वस्याह्नस्या हनन्यतरस्याम् ङौ ढ्रलोपे पूर्वस्य दीर्घोणः सहि वहो रोदवर्णस्य साढ्यै साढ्वा साढेति निगमे संहितायाम् कर्णे लक्षणस्याविष्टाष्टपञ्चमणि भिन्नच्छिन्नच्छिद्र स्रुव स्वस्तिकस्य न हि वृत्ति वृषि व्यधि रुचि सहि तनिषु क्वौ वनगिर्योः संज्ञायाम् कोटरकिंशुलुकादीनाम् वले मतौ बह्वचो नजिरादीनाम्
शरादीनां च इको वहे पीलोः उपसर्गस्य घञ्यमनुष्ये बहुलम् इकः काशे दस्ति अष्टनः संज्ञायाम् छन्दसि च चितेः कपि विश्वस्य वसुराटोः नरे संज्ञायाम् मित्रे चर्षौ मन्त्रे सोमाश्वेन्द्रिय विश्वदेव्यस्य मतौ ओषधेश्च विभक्ताव प्रथमायाम् ऋचि तु नु घ मक्षु तङ्कु त्रोरुष्याणाम् इकः सुञि द्व्यचोतस्तिङः निपातस्य च अन्येषामपि दृश्यते चौ सम्प्रसारणस्य इति तृतीयः पादः। चतुर्थः पादः अङ्गस्य हलः नामि न तिस्रि च तस्रि छन्दस्युभयथा नृ च नोपधायाः सर्वनामस्थाने चासंबुद्धौ वा शपूर्वस्य निगमे सान्तमहतः संयोगस्य अप् त्रिन् त्रिच् स्वस्त्रि नप्त्रि नेष्ट्रि त्वष्ट्रि क्षत्रि होत्रि पोत्रि प्रशास्त्रीणाम् इन्हन् पूषार्यम्णाम् शौ सौ च अत्वसन्तस्य चाधातोः अनुनासिकस्य क्विझलोः क्ङिति अज्झनगमाम् सनि तनोतेर्विभाषा क्रमश्च क्त्वि छ्वोः षूडनुनासिके च ज्वर त्वर सृव्यवि मवामुपधायाश्च राल्लोपः असिद्धवदत्राभात् श्नान्नलोपः अनिदिताम् हल उपधायाः किङिति दंश संज स्वञ्जाम् शपि रञ्जेश्च घञिज भावकरणयोः स्यदो जवे अवोदैधौद्म प्रश्रथ हिमश्रथाः नाञ्चेः पूजायाम् क्त्वि स्कन्दि स्यन्दोः जान्तनशाम् विभाषा भञ्जेश्च चिणि शास इदङ्हलोः शाहौ हन्तेर्जः अनुदात्तोपदेश वनति तनोत्यादीना मनुनासिकलोपो झलि किङिति वाल्यपि न क्तिचि दीर्घश्च गमः क्वौ विड्वनो रनुनासिकस्यात् जनसनखनाम् संझलोः ये विभाषा तनोतेर्यकि सनः क्तिचि लोपश्चास्यान्यतरस्याम् आर्धधातुके भ्रस्जो रोपधयो रमण्यतरस्याम् अतो लोपः यस्य हलः क्यस्य विभाषा णेरनिटि निष्ठायाम् सेटि जनिता मन्त्रे शमिता यज्ञे अयामन्ताल्वाय्येत् विष्णुषु ल्यपि लघुपूर्वात् विभाषापः युप्लुवोर् दीर्घश्छन्दसि क्षियः निष्ठायामण्यदर्थे वा क्रोशदैन्ययोः स्यसिच् सीयुट् तासिषु भावकर्मणोरुपदेशे झन ग्रह दृशाम् वा चिण्वदिट् च दीङो जुडचि किङिति आतो लोप इति च ईद्यति घु मा स्था गा पा जहातिसाम् हलि एर्लिङि वान्यस्य संयोगादेः न ल्यपि मयतेरि दन्यतरस्याम् लुङ् लङ् लृङ् क्ष्वडुदात्तः आडजादीनाम् छन्दस्यपि दृश्यते न माङ् योगे बहुलम् छन्दस्य माङ् योगेऽपि इरयोरे अचि श्नु धातु भ्रुवाम् यिवो रिञगुवङौ अभ्यासस्यासवर्णे स्त्रियाः वांशसोः इणो यण् एरनेकाचो संयोगपूर्वस्य ओः सुपि वर्षाभ्वश्च न भूसुधियोः छन्दस्युभयथा हुष्णुवोः सार्वधातुके भुवोवुग् लुङ्लिटोः ऊदुपधाया गोहः दोषोणौ वा चित्तविरागे मिताम्ह्रस्वः चिर्णमुलोर् दीर्घोऽन्यतरस्याम् खचिह्रस्वः ह्लादो निष्ठायाम् छादेर्घे द्युपसर्गस्य इस्मन्त्रन् क्विषु च गमहनजन खनघसाम् लोपः किङित्यनङि तनिपत्योश्छन्दसि घसि भसोर्हलि च हुझल्भ्यो हेर्धिः श्रु श्ऋणु प्री क्रिवृभ्यश्छन्दसि अङ्गितश्च चिणो लुक् अतो हेः उतश्च प्रत्ययाद संयोगपूर्वात् लोपश्चास्यान्यतरस्याम् वोः नित्यम् करोतेः ये च अत उत्सार्वधातुके श्नसोरल्लोपः श्नाभ्यस्तयोरातः ईहल्यघोः इद्दरिद्रस्य भियोन्यतरस्याम् जहातेश्च आचहौ लोपो यि
घ्वसोरेद्धावभ्यासलोपश्च अत एकहल मध्ये नादेशादेर्लिटि थलि च सेटि त्री फल भज त्रपश्च राधो हिंसायां वा ज्री भ्रमु त्रसाम् फणां च सप्तानां न शस ददवादिगुणानाम् अर्वणस्त्र सावनयः मघवा बहुलम् भस्य पादः पत् वसोः सम्प्रसारणम् वाह ऊठ श्वयुव मघो नाम तद्धिते अल्लोपोनः शपूर्वहन् धृतराज्यामणि विभाषा ङिष्योः न संयोगाद्वमन्तात् अचः उद ईत् आतो धातोः मन्त्रेष्वाङ्यादेरात्मनः तिविंशतेर्डिति टेहे नस्तद्धिते अहनष्टखोरेव ओर्गुणः ढेलोपो कद्रवाः यस्येति च सूर्यतिष्यागस्त्य मत्स्यानां य उपधायाः हलस्तद्धितस्य आपत्यस्य च तद्धिते नाति क्यच् व्योश्च बिल्वकादिभ्यश्छस्य लुक् तुरिष्ठे मेयः सु टेहे स्थूल दूर युव ह्रस्व क्षिप्र क्षुद्राणां यणादिपरं पूर्वस्य च गुणः प्रिय स्थिर स्थिरोरु बहुल गुरु वृद्ध त्रिप्र दीर्घ वृन्दारकाणां प्रस्थ स्फ वर्बंघि गर्वर्षि त्रब्द्राघि वृन्दाः बहोर्लोपो भूच बहोः इष्ठस्य यिट्च ज्यादादीयसः ररितो हलादेर्लघोः विभाषर्जोश्छन्दसि प्रकृत्यैकाच् इनण्यनपत्ये गाथि विदथि केशि गणि पणिनश्च संयोगादिश्च अन् ये चाभावकर्मणोः आत्माध्वानौखे नम पूर्वोपत्ये वर्मणः ब्राह्मो जातौ कार्मस्ताच्छील्ये औक्षमनपत्ये दाण्डिनायन हास्तिनायन आथर्वणिक जहिमाशिनेय वाशिनायनि भ्रौणहत्य धैवत्य सारवैक्ष्वाक मैत्रेय हिरण्मयानि ऋत्व्य वास्त्व्य वास्त्व माध्वी हिरण्ययानि छन्दसि इति षष्ठोऽध्यायः। अथ सप्तमोऽध्यायः। प्रथमः पादः। युवोरनाकौ आयनेयीनीयः फ ढ ख छ घाम् प्रत्ययादीनाम् झोन्तः अदभ्यस्तात् आत्मनेपदेष्वनतः शीङोरुट् वेत्तेर्विभाषा बहुलम् छन्दसि अतोभिस ऐस् बहुलम् छन्दसि नेदमदसोरकोः टा ङसि ङसामि नात्स्याः ङेर्यः सर्वनाम्नः स्मै ङसिञोः स्मात् स्मिनौ पूर्वादिभ्यो नवभ्यो वा जसः षी औङ आपः नपुंसकाच्च जश्ससोः षिः अष्टाभ्य औष् षड्भ्यो लुक् स्वमोर्नपुंसकात् अतोम् अदृढतरादिभ्यः पञ्चभ्यः नेतराच्छन्दसि युष्मदस्मद्भ्याम् ङसोष् ङे प्रथमयोरम् शसो न भ्यसोभ्यम् पञ्चम्या अत् एकवचनस्य च साम आकम् आत औणलः तुह्योस्तातङ्गाशिष्यन्यतरस्याम् विदेहे शतुर्वसुः समासे नय पूर्वे क्त्वोऽल्यप् क्त्वापिच्छन्दसि सुपाम् सुलुक् पूर्वसवर्णाच्छेया डाड्या याजालः अमोमश् लोपस्थ आत्मनेपदेषु ध्वमोध्वात् यजध्वै नमिति च तस्य तात् तप् तनप् तनथनाश्च इदन्तो मसि क्त्वो यक् ष्ट्वीनमिति च स्नात्व्यादयश्च आज्यसेरसु अश्व क्षीर वृष लवणानामात्मप्रीतौ ह्यचि आमि सर्वनाम्नः सुट् त्रेस्त्रयः ह्रस्वनद्यापो नुट् षट्चतुर्भ्यश्च श्रीग्रामण्योश्छन्दसि गोः पादान्ते इदितो नुम् धातोः शेमुचादीनाम् मस्जिनशोर्झलि रधिजभोरचि नेट्यलिटि रधेः रभेरशब्लिटोः लभेश्च आङ्गोयि उपात्प्रशंसायाम् उपसर्गात् खल्घयोः न सुदुर्भ्याम् केवलाभ्याम् विभाषा जीर्णमुलोः उगिदचाम् सर्वनामस्थाने धातोः युजेरसमासे नपुंसकस्य झलचः इकोचि विभक्तौ तृतीयादिषु भाषितपुंस्कम्
पुंवद्गालवस्य अस्थि दधि सक्थ्यक्षणा मनोदात्तः छन्दस्यपि दृश्यते ईच द्विवचने नाभ्यस्ताच्छतुः वानपुंसकस्य आच्छीनद्योर्नुम् शप्ष्यनोर्नित्यम् सावनडुहः दृक् स्ववस् स्वतवसाम् छन्दसि दिव औत् पथि मथ्यरि भुक्षामात् इतोत्सर्वनामस्थाने थोन्थः भस्य टेर्लोपः पुंसोऽसुङ् गोतोणित् णलुत्तमो वा सख्युरसम्बुद्धौ अनङ्सौ ऋदुशनस्पुरुदंसो नेहसाम् च त्रिज्वत्क्रोष्टुः स्त्रियाम् च विभाषा तृतीया दिष्वचि चतुरनडुहो रामुदात्तः अम् सम्बुद्धौ रीत इद्धातोः उपधायाश्च उदोष्ठ्यपूर्वस्य बहुलम् छन्दसि इति प्रथमः पादः। द्वितीयः पादः सिचिवृद्धिः परस्मैपदेषु अतोल्रान्तस्य वद व्रज हलन्तस्याचः नेटि ह्म्यन्त क्षण श्वस जाग्री णिष् व्येदिताम् ऊर्णोतेर्विभाषा अतो हलादेर्लघोः नेड्वशि कृति ति तु त्र त थ सि सु सर कसेषु च एकाच उपदेशे नुदात्तात् श्रुकः किति सनिग्रहगुहोश्च क्रि श्री भ्री व्रि स्तु द्रु श्रु श्रुवो लिटि श्वीदितो निष्ठायाम् यस्य विभाषा आदितश्च विभाषा भावादिकर्मणोः क्षुब्ध स्वान्त ध्वान्त लग्न म्लिष्ट विरिब्ध फाण्ट बाढानि मन्थ मनस्तमः सक्ता विस्पष्टस्वरानायासभृशेषु धृशिषसि वैयात्ये दृढः स्थूलबलयोः प्रभौ परिवृढः कृच्छ्रगहनयोः कषः घुषिरविशब्दने अर्देः सन्निविभ्यः अभेश्चाविदूर्ये णेरध्ययने वृत्तम् वा दान्त शान्त पूर्ण दस्तस्पष्टच्छन्न ज्ञप्ताः ऋष्यमत्वर सङ्घुषास्वनाम् हृषेर्लोमसु अपचितश्च हृह्वरेश्छन्दसि अपरिवृताश्च सोमेह्वरितः ग्रसित स्कभित स्तभितोत्तभित चत्त विकस्ता विशस्त्रि शस्त्रि शास्त्रि तरुत्रि तरूत्रि वरुत्रि वरूत्रि वरूत्री रुज्ज्वलिति क्षरिति क्षमिति वमित्यमितीति च आर्धधातुकस्येड्वलादेः स्नुक्रमो रनात्मने पदनिमित्ते ग्रहो लिटि दीर्घः व्रीतो वा न लिङि सिचि च परस्मैपदेषु इट्सनि वा लिङ्सिचोरात्मनेपदेषु ऋतश्च संयोगादेः स्वरति सूति सूयति धूयूदितो वा रधादिभ्यश्च निरः कुशः इणनिष्ठायाम् तीशसः लुभ रुषरिषः सनीवन्तर्ध भ्रस्ज दम्भु श्री श्री यूर्णु भर ज्ञपि सनाम् क्लिशः क्त्वा निष्ठयोः पूङश्च वसति क्षुधोरिट् अञ्चेः पूजायाम् लुभो विमोहने ज्री व्रश्च्योः क्त्वि उदितो वा से सिचि कृत च्रित छ्रिद त्रिद नृतः गमेरिट् परस्मैपदेषु न वृद्ध्यश्चतुर्भ्यः तासि च क्लृपः अचस्तास्वत्थल्यनिटो नित्यम् उपदेशे त्वतः ऋतो भारद्वाजस्य बभूत्था ततन्थ जगृह्म ववर्थेति निगमे विभाषा सृजिदृशोः इडत्यर्ति व्ययतीनाम् वस्वेकाजाद्घसाम् विभाषा गम हन विद विषाम् सनिम् ससनिवांसम् ऋद्धनोः स्ये अञ्जेः सिचि स्तु सु धूयभ्यः परस्मैपदेषु यमरमनमाताम् सक्च स्मि पूङ् रञ्ज्वशाम् सनि किरश्च पञ्चभ्यः रुदादिभ्यः सार्वधातुके ईशः से ईडजनोर्ध्वे च लिङः सलोपो नन्त्यस्य अतो येयः आतो ङितः आने मुक् ईदासः अष्टन आविभक्तौ रायो हलि युष्मदस्मदो रनादेशे द्वितीयायाम् च प्रथमायाश्च द्विवचने भाषायाम् योचि शेषे लोपः
मपर्यन्तस्य युवावौ द्विवचने यूयवयौजसि त्वाहौसौ तुभ्यमह्यौ ङञि तव ममौ ङसि त्वमावेकवचने प्रत्ययोत्तरपदयोश्च त्रिचतुरोः स्त्रियां तिस्रि चतस्रि अचिररितः जराया जरसन्यतरस्यां यदादीनामः किमः कः कुतिहोः क्वाति तदोः सह सावनन्त्ययोः अदस औसुलोपश्च इदमोमः दश्च यः सौ इदोय् पुंसि अनाप्यकः हलिलोपः मृजेर्वृद्धिः अचोयणिति अत उपधायाः तद्धितेष्वचामादेः किति च इति द्वितीयः पादः। तृतीयः पादः देविका शिंशपा दित्यवाड् दीर्घसत्र श्रेयसामात् केकय मित्रयु प्रलयानां यादेर्यः न युवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्यामैच् द्वारादीनां च न्यग्रोधस्य च केवलस्य न कर्म व्यतिहारे स्वागतादीनां च श्वादेरिङि पदान्तस्यान्यतरस्याम् उत्तरपदस्य अवयवाद् ऋतोः सुसर्वार्धाज्जनपदस्य दिशो मद्राणां प्राचां ग्रामनगराणां संख्यायाः संवत्सरसंख्यस्य च वर्षस्या भविष्यति परिमाणान्तस्या संज्ञा शाणयोः जे प्रोष्ठपदानां हृद्भग सिन्ध्वन्ते पूर्वपदस्य च अनुशतिकादीनां च देवताद्वन्द्वे च नेन्द्रस्य परस्य दीर्घाच्च वरुणस्य प्राचां नगरान्ते जङ्गलधेनु वलजान्तस्य विभाषितमुत्तरम् अर्धात् परिमाणस्य पूर्वस्य तु वा नातः परस्य प्रवाहणस्य ढे तत्प्रत्ययस्य च नयः शुचीश्वर क्षेत्रज्ञ कुशल निपुणानां यथा तथ यथा पुरयोः पर्यायेण हनस्तोच्चिण्णलोः आतोयुक् चिण्कृतोः नोदात्तोपदेशस्य मान्तस्या नाचमेः जनिवध्योश्च अर्ति ह्री व्ली री क्नूयी क्ष्माय्यातां पुग् णौ शाच्छा साह्वा व्यावेपां युक् वो विधूनने युक् लीलो नुग्लुका वन्यतरस्यां स्नेहविपातने भियो हेतुभये शुक् स्फायो वः शदेरगतौतः रुहः पोन्यतरस्यां प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः न यासयोः उदीचा मातः स्थाने यकपूर्वायाः भस्त्रैषाजाध्या द्वास्वा नयपूर्वाणामपि अभाषितपुंस्काच्च आदाचार्याणां ठस्येकः इसु सुक्तान्तात्कः चजोःकु घृण्यतोः न्यङ्क्वादीनां च होहन्तेर्यिणिन्नेषु अभ्यासाच्च हेरचङि संलिटोर्जेः विभाषाचेः नक्वादेः अजिव्रज्योश्च भुजन्युब्जौ पाण्युपतापयोः प्रयाजानुयाजौ यज्ञाङ्गे वञ्चेर्गतौ ओक उचहके ण्य आवश्यके यज याच रुच प्रवचर्चश्च वचो शब्दसंज्ञायां प्रयोज्य नियोज्यौ शक्यार्थे भोज्यं भक्ष्ये घोरलोपो लेटिवा ओतः श्यनि क्षस्याचि लुग्वा दुह दिह लिह गुहामात्मने पदे दन्त्ये शमामष्टानां दीर्घः श्यनि ष्ठिवु क्लमु चमां शिति क्रमः परस्मैपदेषु इषु गमि यमां छः पा घ्रा ध्मा स्था म्ना दाण् दृश्यर्ति सर्ति शद सदां पिब जिघ्र धम तिष्ठ मन यच्छ पश्यर्छ धौ शीय सीदाः ज्ञाजनोर्जा त्वादीनां ह्रस्वः मीनातेर्निगमे मिदेर्गुणः जुसि च सार्वधातुकार्धधातुकयोः जाग्रो विचिर्णल्गित्सु पुगन्तलघुपधस्य च नाभ्यस्तस्याचि पिति सार्वधातुके भूसुवोस्तिङि उतो वृद्धिर्लुकि हलि ऊर्णोतेर्विभाषा गुणो पृक्ते तृणः इम् ब्रुव ईट् यङो वा तुरुस्तु शम्यमः सार्वधातुके अस्ति सिचो पृक्ते बहुलं छन्दसि रुदश्च पञ्चभ्यः अड् गार्ग्य गालवयोः अधः सर्वेषाम् अतो दीर्घो यञि
सुपि च बहुवचने झल्येत ओसि च आङि चापः संबुद्धौ च अम्बार्थ नद्योर ह्रस्वः ह्रस्वस्य गुणः जसि च ऋतो ङि सर्वनामस्थानयोः घेर्ङिति आण नद्याः याडापः सर्वनाम्नः स्याड्ह्रस्वश्च विभाषा द्वितीया तृतीयाभ्याम् ङेराम् नद्याम् नीभ्यः इदुद्भ्याम् औदच्छघेः आङो नास्त्रियाम् इति तृतीयः पादः। चतुर्थः पादः णौ चग्युपधाय ह्रस्वः नाग्लोपि शास्वृदिताम् भ्राज भास भाष दीप जीव मील पीडा मन्यतरस्याम् लोपः पिबतेरि चाभ्यासस्य तिष्ठतेरित् जिघ्रतेर्वा उर्रित् नित्यम् छन्दसि दयतेर्दिगिलिटि ऋतश्च संयोगादेर्गुणः ऋच्छत्रीताम् श्रीद्रीप्राम् ह्रस्वो वा केणः न कपि आपोन्यतरस्याम् ऋदृशोङि गुणः अस्य ते स्थुक् श्वयतेरः पतः पुम् वच शीङः सार्वधातुके गुणः अयङि क्विङिति उपसर्गाद्ध्रस्व ऊहतेः एतेर्लिङि अकृत् सार्वधातुकयोर्दीर्घः च्वौ च रीङ् ऋतः ऋङ् शयग्लिङ्क्षु गुणोर्ति संयोगाद्योः यङि च ईघ्राध्मोः अस्य च्वौ क्यचि च अशनायो दन्यधनाया बुभुक्षा पिपासा गर्धेषु नच्छन्दस्य पुत्रस्य दुरस्युर् द्रविणस्युर् वृषण्यति ऋषण्यति अश्वाघस्यात् देवसुम्नयोर् यजुषि काठके कव्यध्वर पृतनस्यर्चि लोपः द्यति स्यति मास्थामित्तिकिति शाच्छोरन्यतरस्याम् दधातेर्हिः जहातेश्च क्त्वि विभाषा छन्दसि सुधित वसुधित नेमधित धिष्वधिषीय च दोदद्घोः अच उपसर्गात्तः अपोभि सहस्यार्धधातुके तासस्त्योर्लोपः रि च ह एति यीवर्णयोर् दीधीवेव्योः सनि मी मा घु रभ लभ शक पत पदामच इस् आप जप्यरिधामीत् दम्भ इच्च मुचो कर्मकस्य गुणो वा अत्र लोपोऽभ्यासस्य ह्रस्वः हलादिः शेषः शर्पूर्वाः खयः कुहोश्चुः न कवतेर्यङि कृशेश्छन्दसि दाधर्ति दर्धर्ति दर्धर्षि वो भूतु ते तिक्ते लर्ष्यापनी फणत् संसनिष्यदत् करिक्रत् कनिक्रदत् भरिभ्रद् दविध्वतोद विद्युतत् तरित्रतः सरीसृपतम् वरीवृजन् मरमृज्या गनीगन्तीति च उरत् द्युतिस्वाप्योः सम्प्रसारणम् व्यथो लिटि दीर्घ इणः किति अत आदेः तस्मान्नुट् द्विहलः अश्नोतेश्च भवतेरः ससूवेति निगमे निजाम्त्रयाणाम् गुणः श्लौ भृयामित् अर्तिपिपर्त्योश्च बहुलम् छन्दसि संयतः ओः पुयण् ज्यपरे स्रवति शृणोति द्रवति प्रवति प्लवति च्यवतीनाम् वा गुणो यङ्लुकोः दीर्घोकितः नीग् वञ्चु स्रंसु ध्वंसु भ्रंसु कस पत पद स्कन्दाम् नुगतोऽनुनासिकान्तस्य जप जभ दह दश भञ्ज पशाम् च चरफलोश्च उत्परस्यातः ति च रीघृदुपधस्य च रुग्रिकौ च लुकि ऋतश्च सन्वल्लघुनि चङ्परे नग्लोपे दीर्घो लघोः अत् स्मृ द्रि त्वर प्रथ म्रद स्त्री स्पशाम् विभाषा वेष्टिचेष्ट्योः ईचगणः इति सप्तमोऽध्यायः। अष्टमोऽध्यायः। प्रथमः पादः सर्वस्य द्वे तस्य परमाम्रेडितम् अनुदात्तम् च नित्यवीप्सयोः परेर्वर्जने प्रसमुपोदः पादपूरणे उपर्यध्यधसः सामीप्ये वाक्यादेरामन्त्रितस्यासूया सम्मति कोप कुत्सन भर्त्सनेषु एकम् बहुव्रीहिवत् आबाधे च कर्मधारयवदुत्तरेषु प्रकारे गुणवचनस्य अकृच्छ्रे प्रियसुखयोरन्यतरस्याम्
यथास्ये यथायथम् द्वन्द्वम् रहस्य मर्यादा वचन व्युत्क्रमण यज्ञपात्र प्रयोगाभिव्यक्तिषु पदस्य पदात् अनुदात्तम् सर्वमपादादौ आमन्त्रितस्य च युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोर्वान्नावौ बहुवचनस्य वस्नसौ तेमयावेकवचनस्य त्वामौ द्वितीयायाः न च वाह हैव युक्ते पश्यार्थैश्चानालोचने सपूर्वायाः प्रथमाया विभाषा तिङो गोत्रादीनि कुत्सनाभीक्ष्ण्ययोः तिङतिङः न लुट् निपातैर्यद्यदि हन्त कुविन्नेच्चेच्चण कच्चिद्यत्र युक्तम् नः प्रत्यारम्भे सत्यम् प्रश्ने अङ्गाप्रातिलोम्ये हि च छन्दस्यनेकमपि साकाङ्क्षम् यावद्यथाभ्याम् पूजायाम् नानन्तरम् उपसर्गव्यपेतम् च तु पश्य पश्यताहैः पूजायाम् अहो च शेषे विभाषा पुरा च परीप्सायाम् नन्वित्यनुज्ञैषणायाम् किम् क्रियाप्रश्नेऽनुपसर्गमप्रतिषिद्धम् लोपे विभाषा एहि मन्ये प्रहासे लृट् जात्वपूर्वम् किम् वृत्तम् चचिदुत्तरम् आहो उताहो चानन्तरम् शेषे विभाषा गत्यर्थलोटा लृण् चेत् कारकम् सर्वाण्यत् लोट् च विभाषितम् सोपसर्गमनुत्तमम् हन्त च आम एकान्तरमामन्त्रितमनन्तिके यद्धितु परम् छन्दसि चनचिदिव गोत्रादि तद्धि ताम्रेडितेष्वगतेः चादिषु च चवायोगे प्रथमा हेति क्षियायाम् अहेति विनियोगे च चाहलोप एवेत्यवधारणम् चादिलोपे विभाषा वैवावेति च छन्दसि एकान्याभ्याम् समर्थाभ्याम् यद्वृत्तान् नित्यम् पूजनात् पूजितमनुदात्तम् सगतिरपि तिङ् कुत्सने च सुप्यगोत्रादौ गतिर्गतौ तिङिचोदात्तवति आमन्त्रितम् पूर्वमविद्यमानवत् नामन्त्रिते समानाधिकरणे सामान्यवचनम् विभाषितम् विशेषवचने इति प्रथमः पादः। द्वितीयः पादः पूर्वत्रा सिद्धम् न लोपः सुप् स्वर संज्ञा तुग् विधिषु कृति न मुने उदात्त स्वरितयोर्यणः स्वरितोऽनुदात्तस्य एकादेश उदात्ते नोदात्तः स्वरितो वानुदात्ते पदादौ न लोपः प्रातिपदिकान्तस्य न ङि सम्बुद्ध्योः मादुपधायाश्च मतोर्वो यवादिभ्यः झयः संज्ञायाम् आसन्दीवदष्ठीवत् चक्रीवत् कक्षीवत् रुमणवत् चर्मणवती उदन्वानुदधौ च राजन्वान् सौराज्ये छन्दसीरः अनोनुट् नाद्घस्य कृपोरोलः उपसर्गस्यायतौ ग्रो यङि अचि विभाषा परेश्च घाङ्कयोः संयोगान्तस्य लोपः रात्सस्य धी च झलो झलि ह्रस्वादङ्गात् इट ईटि स्कोः संयोगाद्योरन्ते च चोः कुः होढः दादेर्धातोर्घः वा द्रुह मुह श्णुः श्णिहाम् नहोधः आहस्थः व्रश्च भ्रस्ज सृज मृज यज राज भ्राजच्छशाम् शः एकाचो बशो भष् झषन्तस्य स्ध्वोः दधस्तथोश्च झलाम् जशोन्ते झषस्तथोर्धोधः षढोः कहसि रदाभ्याम् निष्ठातो नः पूर्वस्य च दः संयोगादेरातो धातोर्यण्वतः ल्वादिभ्यः ओदितश्च क्षियो दीर्घात् श्योस्पर्शे अञ्चोनपादाने दिवो विजिगीषायाम् निर्वाणो वाते शुशहकः पचोवः क्षायोमः प्रस्त्योन्यतरस्याम् अनुपसर्गात् फुल्ल क्षीब कृशोल्लाघाः नुदविदोन्द त्रा घ्रा ह्रीभ्योऽन्यतरस्याम् न ध्याख्या प्री मूर्छि मदाम् वित्तो भोग प्रत्यययोः भित्तम् शकलम् ऋणमाधमरण्ये न सत्त निषत्तानुत्त प्रतूर्त सूर्त गूर्तानि छन्दसि क्विन् प्रत्ययस्य कुः न शेर्वा मोनो धातोः म्वोश्च ससजुषोरुः अवयाः श्वेतवाः पुरोडाश्च अहन्
रोसुपि अम्नरूधरवरित्युभयथा छन्दसि भुवश्च महाव्याहृतेः वसु स्रंसु ध्वंस्व नडुहां दह तिप्यनस्तेः सिपि धातोरुर्वा दश्च र्वोरुपधाया दीर्घ इकः हलि च उपधायां च न भकुर्छुराम् अदसोसेर्दादु दोमः एत ईद् बहुवचने वाक्यस्य टेः प्लुत उदात्तः प्रत्यभिवादे शूद्रे दूराद्धूते च हैहे प्रयोगे हैहयोः गुरोरनृतो नन्त्यस्याप्येकैकस्य प्राचाम् ओमभ्यादाने ये यज्ञकर्मणि प्रणवष्टेः याज्यान्तः ब्रूहि प्रेष्य श्रौषड् वौषडावहानामादेः अग्नीत्प्रेषणे परस्य च विभाषा पृष्ठप्रतिवचने हेः निगृह्यानुयोगे च आम्रेडितं भर्त्सने अङ्गयुक्तं तिङाकाङ्क्षं विचार्यमाणानां पूर्वं तु भाषायां प्रतिश्रवणे च अनुदात्तं प्रश्नान्ताभिपूजितयोः चिदिति चोपमार्थे प्रयुज्यमाने उपरि स्विदासीदिति च स्वरितमाम्रेडिते सूयासम्मति कोप कुत्सनेषु क्षियाशीः प्रैषेषु तिङाकाङ्क्षम् अनन्त्यस्यापि प्रश्नाख्यानयोः प्लुता वै च इदुतौ एचो प्रगृह्यस्यादूराद्धूते पूर्वस्यार्धस्यादुत्तरस्येदुतौ तयोर्यवावचि संहितायाम् इति द्वितीयः पादः। तृतीयः पादः मतुवसोरु सम्बुद्धौ छन्दसि अत्रानुनासिकः पूर्वस्य तु वा आतोटि नित्यम् अनुनासिकात् परोऽनुस्वारः समः सुटि पुमः खय्यम् परे नश्छव्यप्रशान् उभयथर्क्षु दीर्घादटि समानपादे नृन् पे स्वतवान् पायौ कानाम्रेडिते ढोढे लोपः रोरि खरवसानयोर् विसर्जनीयः रोः सुपि भो भगो अघो अपूर्वस्य योषि व्योर्लघु प्रयत्नतरः शाकटायनस्य लोपः शाकल्यस्य ओतोगार्ग्यस्य ऊञि च पदे हलि सर्वेषाम् मोनुस्वारः नश्चापदान्तस्य झलि मोराजि समः क्वौ हेमपरे वा न परेनः ङ्णोः कुक्टुक् शरि डहसि धुट् नश्च षितुक् ङमो ह्रस्वादचि ङमुण् नित्यम् मय उञो वो वा विसर्जनीयस्य सः शर्परे विसर्जनीयः वा शरि कुप्वोः कपौ च सोपदादौ इणः शः नमस्पुरसोर्गत्योः इदुदुपधस्य चाप्रत्ययस्य तिरसोऽन्यतरस्याम् द्विस्त्रिश्चतुरिति कृत्वोऽर्थे इसुसोः सामर्थ्ये नित्यम् समासे नुत्तरपदस्थस्य अतः क्री कमि कंस कुम्भ पात्र कुशा करणीष्वनव्ययस्य अधः शिरसि पदे कस्कादिषु च छन्दसि वा प्राम्रेडितयोः कः करति कृधि कृतेष्वनदितेः पञ्चम्याः परापध्यर्थे पातौ च बहुलम् षष्ठ्याः पति पुत्र पृष्ठ पार पद पयस्पोषेषु इडाया वा अपदान्तस्य मूर्धन्यः सहे साडः सः इणुकोः नुम् विसर्जनीय शर् व्यवायेऽपि आदेशप्रत्यययोः शासि वसि घसीनाम् च स्तौतिण्योरेव षण्यभ्यासात् सह स्विदि स्वदि सहीनाम् च प्राक् सितादड् व्यवायेऽपि स्थादिष्वभ्यासेन चाभ्यासस्य उपसर्गात् सुनोति सुवति स्यति स्तौति स्तोभति स्था सेनय सेध सिच संज स्वञ्जाम् सदिरप्रतेः स्तन्भेः अवाच्चालम्बना विदूर्ययोः वेश्च स्वनो भोजने परिनिविभ्यः सेवसितसय सिवु सह सुट् स्तु स्वञ्जाम् शिवादीनाम् वाड्व्यवायेऽपि अनु विपर्यभिनिभ्यः स्यन्दतेरप्राणिषु वेहे स्कन्देरनिष्ठायाम् परेश्च परिस्कन्दः प्राच्यभरतेषु स्फुरति स्फुलत्योर्निर्निविभ्यः वेहे स्कभ्नातेर्नित्यम् इणः शीध्वम्
लुङ् लिटाम् भोङ्गात् विभाषेटः समासेऽङ्गुलेः सङ्गः भीरोः स्थानम् अग्नेः स्तुत् स्तोम सोमाः ज्योतिरायुषः स्तोमः मातृपितृभ्याम् स्वसा मातुः पितुर्भ्या मन्यतरस्याम् अभिनिसः स्तनः शब्दसंज्ञायाम् उपसर्ग प्रादुर्भ्यामस्तिर्यच् परः सुविनिर्दुर्भ्यः सुपि सूति समाः निनदीभ्याम् स्नातेः कौशले सूत्रम् प्रतिष्णातम् कपिष्ठलो गोत्रे पृष्ठोग्रगामिनि वृक्षासनयोर्विष्टरः छन्दो नाम्नि च गवि युधिभ्याम् स्थिरः वि कु शमि परिभ्य स्थलम् अम्बाम्ब गोभूमि सव्याप द्वित्रि कु शेकु शङ्क्वङ्गु मञ्जि पुञ्जि परमे बर्हिर्दिव्यग्निभ्यः स्थः सुषामादिषु च एति संज्ञायामगात् नक्षत्राद्वा ह्रस्वात्तादौ तद्धिते निसस्तपता वना सेवने युष्मत्तत्ततक्षुः श्वन्तः पादम् यजुष्ये केशाम् स्तुत स्तोमयोश्छन्दसि पूर्वपदात् सुञः सनोतेरनः सहेः पृतनर्ताभ्याम् च न रपर सृपि सृजि स्पृशि स्पृहि सवनादीनाम् सात्पदाद्योः सिचो यङि सेधतेर्गतौ प्रतिस्तब्ध निस्तब्धौ च सोढः स्तम्भु सिवु सहाम् चङि सुनोतेः स्यसनोः सदेः परस्य लिटि निव्यभिभ्योऽड्व्यवाये वा छन्दसि इति तृतीयः पादः। चतुर्थः पादः रसाभ्याम् नोणः समानपदे अट्कुप्वाङ् नुम् व्यवायेऽपि पूर्वपदात् संज्ञायामगः वनम् पुरगा मिश्रका सिद्ध्रका सारिका कोटराग्रेभ्यः प्रनिरन्तः शरेक्षु प्लक्षाम्र कार्ष्य खदिर पीयूक्षाभ्यो संज्ञायामपि विभाषौषधि वनस्पतिभ्यः अह्नोदन्तात् वाहनमाहितात् पानम् देशे वा भावकरणयोः प्रातिपदिकान्त नुम् विभक्तिषु च एकाजुत्तरपदेणः कुमति च उपसर्गा दशमासेऽपि णोपदेशस्य हिनुमीना आनिलोट् नेर् गद नद पत पद घु मा स्यति हन्ति याति वाति द्राति साति वपति वहति शाम्यति चिनोति देग्धिषु च शेषे विभाषा कखादावशान्त उपदेशे अनितेरन्तः उभौ साभ्यासस्य हन्तेरत्पूर्वस्य वमोर्वा अन्तरदेशे अयनम् च छन्दस्यरि दवग्रहात् नश्च धातुस्थोरुषुभ्यः उपसर्गादनोत्परः कृत्यचः णेर्विभाषा हलश्चेजुपधात् इजादेः सनुमः वा निंस निक्ष निन्दाम् न भा भू पू कमि गमि प्यायी वेपाम् षात्पदान्तात् नशेः शान्तस्य पदान्तस्य पदव्यवायेऽपि क्षुभ्नादिषु च स्तोः ष्टुनाष्टुः ष्टुनाष्टुः न पदान्ताट्टोरनाम् तोहुषि षात् यरोनुनासिकेऽनुनासिको वा अचोरहाभ्याम् द्वे अनचि च नादिन्याक्रोशे पुत्रस्य शरोचि त्रिप्रभृतिषु शाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणाम् झलाम् जश् झषि अभ्यासे चर्च खरि च वावसाने अणो प्रगृह्यस्यानुनासिकः अनुस्वारस्य ययि परसवर्णः वापदान्तस्य तोर्लि उदः स्थास्तम्भोः पूर्वस्य झयो होन्यतरस्याम् षष्छोटि हलो यमाम् यमिलोपः झरो झरिसवर्णे उदात्तादनुदात्तस्य स्वरितः नोदात्त स्वरितोदय मगार्ग्य काश्यप गालवानाम् अ इति अष्टमोऽध्यायः। अथ च श्रीपाणिनिमुनिप्रणीतः अष्टाध्यायी सूत्रपाठः समाप्तः। तपस्यता पाणिनिना महात्मना क्रमोपनद्धम् बटुबुद्धिवर्धकम्
समर्पितं व्याकृतिरत्नमद्भुतं बहूपकारी क्वनुहापितं बुधैः सदा ध्येया सर्वैः निगमसदृशी पाणिनिमुनेः अहो अष्टाध्यायी झटिति पदबोधप्रणयिनी सुपूर्णा वैज्ञानी ध्रुवमतिशयाह्लादजननी स्वयं स्वार्थं ब्रूते क्रमनियमपाठेन सुगमा।